श्री धूमावती गायत्री। ॐ धूमावत्यै विद्महे संहारिण्यै धीमहि तन्नो धूमा प्रचोदयात्। धूमावती मन्त्रः। ॐ धूम धूम धूमावती स्वाहा। श्री धूमावती स्तोत्रम्। प्रातर्या स्यात् कुमारी कुसुमकलिकया जापमाला जपन्ती। मध्याह्ने प्रौढरूपा विकसितवदना चारुनेत्रा निशायां। सन्ध्यायां वृद्धरूपा गलितकुचयुगा मुण्डमालां वहन्ती। सा देवी देवदेवी त्रिभुवनजननी कालिका पातु युष्मान्। बद्धा कट्वाङ्गखेटौ कपिलवरजटामण्डलं पद्मयोनेः कृत्वा दैत्योत्तमाङ्गैः स्रजमुरसि शिरः शेखरं तार्क्ष्यपक्षैः। पूर्णं रक्तैः सुराणां यममहिषमहाशृङ्गमादाय पाणौ पायाद्वो वन्द्यमानप्रलयमुदितया भैरवः कालरात्र्यां। चर्वन्तीम् अस्थिखण्डं प्रकटकटकटा शब्दसङ्घातमुग्रं कुर्वाणा प्रेतमध्ये कहः कह कह हास्यमुग्रं कृशाङ्गी। नित्यं नित्यप्रसक्ता डमरुडमडिमान् स्मारयन्ती मुखाब्जं पायानश्चण्डिकेयं जजमझमझमा जल्पमाना भ्रमन्ती। टं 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 टटं टा प्रकर टमटमानादघण्टा वहन्ती। स्फें स्फें स्फेस्कारकारा टकटकितहसा नादसङ्घट्टभीमा। लोलामुण्डाग्रमाला ललहलहलहालोललोलाग्रवाचं चर्वन्ती चण्डमुण्डं मटमटमटितैश्चर्वयन्ती पुनातु। वामे कर्णे मृगाङ्कं प्रलयपरिगतं दक्षिणे सूर्यबिम्बं कण्ठे नक्षत्रहारं वरविकटजटाजूटके मुण्डमालां स्कन्धे कृत्वोरगेन्द्रध्वजनिकरयुतं ब्रह्मकङ्कालभारं संहारे धारयन्ती मम हरतु भयं भद्रदा भद्रकाली। तैलाव्यक्तैकवेणी त्रपुमयविलसत्कर्णिका क्रान्तकर्णा लौहेनैकेन कृत्वा चरणनलिनकामात्मनः पादशोभां दिग्वासा रासभेन ग्रसति जगदिदं या यवाकर्णपूरा। वर्षिण्यातिप्रवृद्धा ध्वजविततभुजा भासि देवि त्वमेव। सङ्ग्रामे हेतिकृतैः सरुधिरदशनैर्यद्भटानां शिरोभिः मालामावध्य मूर्ध्नि ध्वजविततभुजा त्वं श्मशाने प्रविष्टा। दृष्टा भूतप्रभूतैः पृथुधरजगनाबद्धनागेन्द्रकाञ्ची शैलाग्रव्यग्रहस्ता मधुरुधिर सदा ताम्रनेत्रा निशायां। दंष्ट्रा रौद्रे मुखेऽस्मिस्तव विशति जगद्देवि सर्वक्षणार्धात्। संसारस्यान्तकाले नररुधिरवशा सम्प्लवे धूमधूम्रे काली कापालिकी सा शवशयनरता योगिनी योगमुद्रा। रक्ता वृद्धिसभास्ता मरणभयहरा त्वं शिवा चण्डघण्टा। धूमावत्यष्टकं पुण्यं सर्वापद्विनिवारकं यः पठेत् साधको भक्त्या। सिद्धिं विन्दति वाञ्छितां। महापदि महाघोरे महारोगे महारिणे शत्रोच्चाटे मारणादौ जन्तूनां मोहने तथा। पठेत् स्तोत्रमिदं देवि सर्वत्र सिद्धिभाग् भवेत्। देवदानवगन्धर्व यक्षराक्षसपन्नगाः सिंहव्याघ्रादिकाः सर्वे स्तोत्रस्मरणमात्रतः दूरात् दूरतरं यान्ति किं पुनर्मानुषादयः। स्तोत्रेण अनेन देवेशि किं न सिद्ध्यति भूतले। सर्वशान्तिर्भवेद्देवि अन्ते निर्वाणतां व्रजेत्। इति ऊर्ध्वाम्नाये धूमावती स्तोत्रम्।